वार्तावली रुचिमन्तः प्रियदर्शकाः विनम्रम् अभिवादनम्। नूतनोऽयं साधारण नाम संवत्सरः भवतां समेषां कृते शुभंकरो भवतु इति कामना पूर्वकं विशिष्टमेकम् अंकम् आदाय पुनरुपस्थिताः वयम्। एषा अहं ज्योतिः। अहं चास्मि ऋचा। नूतन संवत्सरेण सहैव भवद्भ्यः सर्वेभ्यः चैत्र नवरात्रि पर्वणः माङ्गलिक शुभाशयाः। ऋचे, नवरात्रि पर्व तावत् क्षमा शक्ति विद्यादिकान् भगवत्याः दैवी गुणान् स्वजीवने धारयितुम् अस्मान् प्रबोधयति। सत्यम्। अस्मदीयम् अद्यतन सुभाषितमपि श्रेष्ठभूषणस्वरूपान् गुणान् एव प्रख्यापयति। ऐश्वर्यस्य विभूषणं सुजनता, शौर्यस्य वाक्संयमो, ज्ञानस्योपशमः कुलस्य विनयो, वित्तस्य पात्रे व्ययः, अक्रोधस्तपसः क्षमा बलवता, धर्मस्य निर्व्याजता, सर्वेषामपि सर्वकारणमिदं शीलं परं भूषणम्। ऐश्वर्य का विभूषण सुजनता, शौर्य का वाक संयम, ज्ञान का शांति, कुल का विनय, धन का सत्पात्र को दान, तप का अक्रोध, बलवान का क्षमा तथा धर्म का भूषण निश्चलता है। किंतु इन सब गुणों का मूल कारण शील इन सभी का सर्वश्रेष्ठ आभूषण है। Jewel of majesty is goodness. Restraint of speech is the jewel of valor. Peace is the manifestation of wisdom. Humility is the jewel of a good family. Help to the needy is the jewel of wealth. Forgiveness is the jewel of power. And a pure heart is the jewel of all virtues. शोभना सूक्तिरेषा। शीलेन रक्षितो जीवः न केनापि अभिभूयते। तर्हि गुणावधारणेन सह एव बहुविध वैश्विक घटनानां परिज्ञानाय प्रयामः प्रवाही वार्ताः प्रति। देशे बृहत्तमार्थिक परिष्कार रूपिणा वस्तु सेवा कर विधेयकेन सह सम्बद्धानि सर्वाण्यपि चत्वारि विधेयकानि लोकसभया अभ्युपगतानि। सीजीएसटी, आईजीएसटी, यूटीजीएसटी राज्यानाम् अनुदानं चेति येषाम् अभ्युपगमनानन्तरं जीएसटी विधेयकमिदं राज्यसभायै प्रेषयिष्यते। राज्यसम्बद्ध वस्तुसेवाकर विधेयकं राज्यीय विधानसभाभिः अभ्युपगमिष्यते। ततश्च विधेयकमिदं सम्पूर्णदेशे प्रवर्तिष्यते। प्रधानमंत्री श्री नरेंद्र मोदी ब्रह्मकुमारीति संस्थया आयोजितमेकं कार्यक्रमं वीडियो कॉन्फरेन्सिंग इति दृश्यश्रव्य प्रसारण माध्यमेन समबोधयत्। असौ उदीरयत् यद् येषाम् आदर्शानां तत्त्वानां च आधारेण ब्रह्मकुमारी संस्थया ब्रह्मकुमारी आन्दोलनं प्रवर्त्यते तानि समग्रस्यापि विश्वस्य कृते मार्गदर्शकानि सिद्ध्यन्ति। राष्ट्रपतिना श्री प्रणव मुखर्जिना राष्ट्रपति भवने समायोजिते अलंकरण समारोहे डॉक्टर मुरली मनोहर जोशी, शरद पवार सहिताः चत्वारो जनाः पद्म विभूषण बिरुदेन सभाजिताः। स्वामी निरञ्जनानन्द सरस्वती, राजकुमारी महाचक्री सिरिन्धोन सहिताः त्रयो जनाः पद्मभूषण सम्मानेन बहुमानिताः। विराट कोहली, अनुराधा पौडवाल, चमुकृष्ण शास्त्री समेताः 30 जनाः समाजसेवार्थं, कलासाहित्यक्षेत्रे, क्रीडाक्षेत्रे च विशिष्ट योगदानार्थं पद्मश्रीः इति बहुमानेन सम्मानिताः। सर्वोच्च न्यायालयेन त्रिवारं तलाकोच्चारण प्रकरणं 5 न्यायाधीशानां सांविधानिक पीठाय समर्पितम्। अस्मिन् प्रकरणे मे मासस्य 11 दिनाङ्के वादश्रवणं भविता। निःशेषदेशात् पञ्जीकारित याचिकासु त्रिवारं तलाकोच्चारण प्रथाम् असंविधानिकीं प्रतिपाद्य अस्याः निरसनम् अभियाचितमस्ति। देशस्य नवसंख्याकेषु राज्येषु मार्च मासे एव ऊष्मणा प्राक्तनमानकानि अतिक्रान्तानि। दिल्ल्यां मार्च मासे ऊष्मा प्रकोपः विगत 7 वर्षेषु सर्वाधिकः परित्रासकः सिद्धः। राजस्थान, गुजरात, पश्चिम बंगाल, हरियाणा राज्येष्वपि तापमानं 40° मितां मितिम् अतिशेति। महाराष्ट्रे ग्रीष्माधिक्येन 5 जनाः पञ्चत्वं गताः।
राष्ट्रपतिः श्री प्रणव मुखर्जी नमामि ब्रह्मपुत्र महोत्सवम् उद्घाटयत्। 5 दिवसव्यापिनः नमामि ब्रह्मपुत्र इति महोत्सवस्य आयोजनम् असमराज्ये विभिन्नसमुदायानां मध्ये सम्बन्धसुदृढीकरणमालक्ष्य विधीयते। अस्मिन् अवसरे ब्रह्मपुत्रनद्याः नीराजनं, पारम्परिकक्रीडाः, चलच्चित्रप्रदर्शनं, सङ्गोष्ठ्यायोजनं, प्रदर्शन्यश्च समनुष्ठीयन्ते। देशे एप्रिल् मासस्य प्रथमदिनाङ्कात् BS3 इति मानकीयवाहनानां विक्रयः सर्वोच्चन्यायालयेन प्रतिषिद्धः। शीर्षन्यायालयेन प्रोच्यते यत् जनतायाः स्वास्थ्यं स्वयंचालितवाहनसमवायानां व्यावसायिकहितेभ्योऽपि अधिकं महत्त्वपूर्णम्। अशेषेऽपि देशे चैत्रनवरात्रिपर्व महता हर्षोल्लासेन आमान्यते। भारतीयनववर्षारम्भेण साकं महाराष्ट्रे गुडीपड़वा पर्व, आन्ध्रप्रदेशे च उगादी पर्व आमानितम्। भारत ऑस्ट्रेलिया देशयोर्मध्ये प्रवर्तमाना चतुस्पर्धात्मिका निकष क्रिकेट श्रृंखला भारतेन विजयद्वयपूर्वकं विजिता। स्पर्धैका अनिर्णीता एव समाप्ता। रवीन्द्र जडेजा स्पर्धापुरुषः, श्रृंखलापुरुषश्च घोषितः। विराट कोहलिना नायकत्वे भारतेन अयम् अनारतं 7मः श्रृंखलाविजयो दिघतः। एकं प्रणयगीतं लहरीणा हो, कथं वार्तावल्याः मध्ये एव गानपरा सञ्जाता त्वं? रिचे, किमेतत्? नायं परिधिप्रभागः। ज्योतिः संस्कृतमाधुरी मां मोहयति। अपि जानासि, संस्कृतमाधुरी एषा सद्यः एव नवदिल्ल्यां सम्पन्ने अखिल भारतीय संस्कृत छात्र सम्मेलने व्यापकस्तरे वैपुल्येन च लोकैरनुभूता। जानामि, दिल्ली संस्कृत अकादम्या आयोजितं 3 दिवसीयमिदम् अखिल भारतीय संस्कृत छात्र सम्मेलनं संस्कृताध्यायिनां प्रगल्भ शोधपत्र प्रस्तुत्या सह एव संस्कृत वाद्यवृन्देन वीथीनाट्यद्वयेन चापि अपूर्वताम् आपन्नम्। प्रस्तूयते तद्गतमेव वृत्तमेकम्। गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि श्रीगणेशाय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि। दिल्ली संस्कृताकादम्याः 3 दिवसीयस्य अखिल भारतीय संस्कृत छात्र सम्मेलनस्योद्घाटनं दिल्लीस्थे विज्ञानभवने मार्च मासीये 27 दिने गणमान्यानाम् उपस्थितौ अभवत्। सम्पूर्णदेशेभ्यः आगतैः छात्रैः गणित, भूगोल, खगोल, ज्योतिष, आयुर्वेद, योगादि विषयान् अभिलक्ष्य शोधपत्राणि प्रस्तुतानि। प्रथमे दिने चलचित्रगीतावली इति सांस्कृतिक कार्यक्रमे नादप्रकर्ष इति संस्कृत वाद्यवृन्दस्य गीतप्रस्तुतिः विशेषाकर्षणत्वेन आसीत्। जनता सर्वं जानाति जनतेयम् अयि किमभ्यन्तरे अयि किं बहिरङ्गे किमभ्यन्तरे किं बहिरङ्गे इयं सर्वमभिजानाति जनतेयम्। नादप्रकर्ष इति संघः दिल्ल्याः एकमात्रं संस्कृतवाद्यवृन्दं वर्तते। इदं च सुप्रसिद्ध हिंदी चलचित्रगीतानां संस्कृतानुवादान् प्रस्तौति। अस्मिन् वाद्यवृन्दे राजेश उपाध्यायः, रामेश्वरी शर्मा च गानप्रस्तोतारौ अवर्तताम्। अधिक से अधिक संस्कृत गीतों को सुनें और साथियों को भी सुनाएं, जिससे कि हमारी भाषा का विकास, जब ये जन जन तक पहुंचेगी तभी इस भाषा का विकास होगा, ऐसा मेरा मानना है। आप और आएँ, इस विधा में पढ़ें, संस्कृत को इसे आगे बढ़ाएं, और अगर मेरा ये छोटा सा प्रयास लोगों को इससे जोड़ता है तो ये मेरे लिए बहुत बड़ा सौभाग्य की बात होगी। संगीतमाध्यमेन भारतीय जनमानसेषु संगीत संस्कृत भाषयोः प्रचार प्रसारः खलु अस्य वाद्यवृन्दस्य लक्ष्यं वर्तते। लाइव श्रुत्वा मया बहु आनन्दम् अनुभूतम् इति मन्ये।
नया एक्सपीरियंस था कि अपनी दैवीय भाषा को देखते हुए कि कैसे बॉलीवुड में उसको गाया गया है। मैं संस्कृत की नहीं हूँ, मैं मुझे फिर भी इसमें सॉन्ग्स जो थे वो मुझे बहुत अच्छे लगे। दो दिल मिल रहे हैं वो बहुत अच्छा लगा। सम्मेलनस्य द्वितीये दिने दिल्ली विश्वविद्यालयस्य छात्रैः नाटकद्वयं प्रस्तुतम्। तृतीय दिने समापनाधिवेशने विविधछात्रैः स्वीयानुभवाः विशदीकृताः। प्रतिष्ठापूर्णे विज्ञानभवने आयोजितं स्वप्रकारकम् आद्यम् एतत् संस्कृतछात्रसम्मेलनं नूनम् ऐतिहासिकं प्रकीर्त्यते। गीतानि कस्मै न रोचन्ते, तत्रापि हिंदी सुप्रसिद्धगीतानां तु का कथा। किन्तु यदि कथयामि अहम् एतानि गीतानि संस्कृते वर्तन्ते तानि सहसा भवन्तः आकुण्ठिताः भविष्यन्ति। आम्, विज्ञानभवने दिल्ली संस्कृत अकादम्या त्रिदिवसीय अखिल भारतीय छात्र सम्मेलने संस्कृते गीतानि गीतेषु एतेषु सुरसामग्री लता मंगेशकरः, आशा भोसले, सोनू निगम इत्येषां गीतानि छायांकनकारेण मलकीत सिंहेन सह अहं संजयः, डीडी न्यूज़, नवदिल्ली। भारतस्य राजधान्यां सुप्रतिष्ठिते विज्ञानभवने संस्कृतरसधारायाः अभिषिञ्चनं सर्वथा ऐतिहासिकोऽयं घटनाक्रमः। गौरवम् अनुभवामि अहमपि। संस्कृतमेव विविधभाषा भाषणोऽपि सर्वान् एकसूत्रे ग्रथयति। तदर्थमेव च सकलैः संस्कृतम् अध्येतव्यं सरलपद्धत्या। तच्चापि वार्तावल्यामेव उपपाद्यते गीतान्तकारी सुगमपद्धत्या। नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृतशिक्षणकक्षायां भवतीनां च हार्दं स्वागतं। पूर्वतनकक्षायां वयं सन्धिं पठितवन्तः। अद्य पुनः सन्धिमेव पठिष्यामः। अहं पाठयामि, अहं शिक्षकोऽस्मि। भवान् पठति, भवान् छात्रोऽस्ति। एवमेव यदा हलन्त म व्यञ्जनस्य अनन्तरं कोऽपि व्यञ्जना भवेत् तदा हलन्त म अनुस्वारः भवति। यथा अयं खादति, अयम् इत्यस्य कृते अयं खादति अनुस्वारः भवति। अहं वदामि इत्यस्य कृते अहम् अनुस्वारः भवति। यदा म वर्णः हलन्तः भवति तत्पश्चात् व्यञ्जनवर्णः भवति, तदा हलन्त म कृते अनुस्वारः भवति। अनुस्वारस्य स्थितिः एवं भवति। अयं खादति, अहं वदामि। अधुना परसवर्णसन्धिः। यदा पूर्ववर्णः अपदान्त अनुस्वारः भवति, अनन्तरं व्यञ्जनवर्णाः भवन्ति, तदा तस्य अनुस्वारस्य कृते तस्य वर्णस्य पंचमः वर्णः भवति। यथा अंकः, किं जातः? पंचमवर्णः ङ, अंकः। एवमेव अंगम, पंचमवर्णः अंग, दम डः, किं जातं? दण्डः, पंचमवर्णः दण्ड। एवमेव कंटकः, कंटकः किं भवति? कंठः किं भवति? मम अंगम, अंकः, एकः अंकः। यदा पूर्ववर्णः पदान्तः भवति तदा विकल्पेन पंचमवर्णः भवति। यथा त्वं करोषि, उभौ भवतः। त्वं करोषि, श्रुतं चैव, यथा गुरुं नमति, द्वौ एव भवतः। गुरुं नमति विकल्पेन पंचमवर्णः भवति, गुरुं नमति। एवमेव नदीं तरति, किं भवति? नदीं तरति। सम्यक् दीर्घेषु वाक्येषु सन्धिं कृत्वा
तत्र तेषां सूत्ररूपेण वाक्यं भवति। अहं शिक्षकोऽस्मि, एषः छात्रोऽस्ति, क्रियापदेन एव वाक्यस्य ज्ञानं भवति, संस्कृतभाषायां विशेषता वर्तते यत् सूत्ररूपेण अपि वाक्यस्य निर्माणं भवति। अहं शत्रुघ्नः अस्मि, शत्रुघ्नोऽस्मि। अधुना एकं गीतं। मा पीडय प्रकृतिम् असहायाम्, अंके तस्या वयं वसामः, गतिर्जीवनं तस्या कृपया, श्वासोच्छ्वासः कृपया तस्याः, अंके तस्या वयं वसामः, संसारेऽस्मिन् जीवजन्तुभिः लब्धा तस्या स्निग्धच्छाया, मा दूषय स्वविकारः प्रकृतिम्, मा पीडय प्रकृतिम् असहायाम्, अंके तस्या वयं वसामः। आगामी सप्ताहे पुनः मिलिष्यामः। तावत्पर्यन्तं नमस्कारः। ज्योतिः गीतनाट्यादिकं किल कस्मै न प्रियम्। एषाम् उल्लेखस्तु मां बाल्यकालं स्मारयति। तत्र पितामही द्वारा प्रतिरात्रं कथानिरूपणं, पंचतंत्र कथानिरूपणं। पंचतंत्र कथा मह्यम् अधुनापि बहु रोचते। एवं तर्हि किमर्थं विलम्बः? पश्यामस्तावत् पंचतन्त्रीयाम् अन्यतमकथाम्। नमो नमः दर्शकाः, पुनरागताः वयं नूतने संवत्सरे नूतनां पंचतन्त्रीयां कथां समादाय। नूनं पंचतन्त्रकथा साहित्यं सरस सरल कोमलपदललितं मनोरञ्जकं च अस्त्येव। सहैव भावगाम्भीर्यं सुबोधनिरूपणशैलीयुतं चेतोहरं चापि वर्तते। अतः आसां कथानां समाजे उपयोगिता स्वयमेव सिद्ध्यति। तर्हि आयान्तु पश्यामस्तावद् अद्यतनीं मूर्खगर्दभकथाम्। एकदा वनराजः सिंहः गजेन सह युद्धे आघातयुक्तः जातः। तस्य एकः चाटुकारः मन्त्री श्रृगालः आसीत्। यदा सिंहः आखेटकरणे अशक्तः अभवत् तदा श्रृगालः अवदत्, महाराज, भवान् तु अधुना आखेटकरणे अशक्तः अस्ति। वयं तु बुभुक्षया मरिष्यामः। त्वं यदि कमपि पशुं वञ्चनेन अत्र आनेष्यसि तदा अहं तं मारयित्वा अस्माकं भोजनव्यवस्थां करिष्यामि। आं महाराज, अहं प्रयासं करोमि। तदा श्रृगालः ततः अगच्छत्। सः एकं स्थूलं गर्दभं दृष्टवान्। सः तस्य समीपं गत्वा अवदत्, अरे मित्र, त्वं तु कृशः एव जायमानः असि। अहं किं करवाणि? मम स्वामी तु मत्तः बहु कार्यं कारयति। अरे त्वं चिन्तां मा कुरु, मम स्वामी बहु दयालुः अस्ति। त्वं मया सह तस्य पार्श्वे चल, तत्र मन्त्रिपदमपि रिक्तमस्ति। तस्य वार्ताभिः प्रसन्नो भूत्वा गर्दभः तेन सह अचलत्। सिंहः तं दृष्ट्वा आक्रमणम् अकरोत्, परञ्च लक्षच्युतिकारणेन गर्दभः ततः अधावत्। श्रृगालः खिन्नः भूत्वा अवदत्, महाराज, भवतामेव दोषः अस्ति। मन्येऽहं ममेव दोषः, परञ्च यदि त्वं पुनः गर्दभं केनापि प्रकारेण अत्र आनेष्यसि
तदा अहं निश्चयेन आखेटं करिष्यामि। शृगालः पुनः गर्दभस्य पार्श्वे अगच्छत् तथा च अवदत्, अरे मित्र, त्वं ततः किमर्थम् अधावत्? अस्माकं राजा तु तव आलिङ्गनाय उत्साहे कूर्दनम् अकरोत्। एवमासीत् किम्? अहं चिन्तितवान् यत् सः मां मारयितुं कूर्दनं कृतवान्। न मित्र, अधुना त्वम् अविलम्बेन मया सह चल। महाराजः तव आगमनाय उत्साहितः अस्ति। गर्दभः पुनः शृगालेन सह सिंहस्य पार्श्वे अगच्छत्। अधुना सिंहः पूर्णतया सज्जितः आसीत्। सः तस्योपरि आक्रमणं कृत्वा गर्दभं हतवान्। स्वमूर्खत्वेन गर्दभः मारितः। अतः विश्वासो नैव कर्तव्यो मधुरासु खलोक्तिषु। तर्हि किमत्र अधिगतं भवद्भिः? वस्तुतः वञ्चनाम् अनुवर्तमानाः वञ्चकाः सज्जनान् सरलहृदयान् छलयन्ति, वञ्चयन्ति च, मानवीयमूल्यबोधं च खण्डयन्ति। अतः सज्जनैरपि आत्मरक्षायै व्यावहारिकताबोधं विना सर्वेषां मधुरभाषिणां विश्वासो नैव कार्यः। व्यावहारिकक्षेत्रे इदं विवेकसूत्रम् अस्माभिः सर्वैः सर्वदा नूनमेव उपादेयम्। नमो नमः। पंचतंत्र कथामनु अस्माकं दर्शकाः सोत्कण्ठं प्रतीक्षारताः सन्ति। गीतानुवाद स्पर्धा विजेतुः नाम परिज्ञातुम्। ये जीवन है इति पिया का घर चलचित्रात् संचित गीतस्य अनुवाद स्पर्धायाम् अद्य विजेता अस्ति ओडिशातः डॉक्टर हरे कृष्ण मेहरः। ये जीवन है, इस जीवन का यही है, यही है, यही है रंग रूप। वर्धापनानि महोदय। जीवनमित्थं जीवनस्यास्य इदं वै रङ्गरूपं जीवनमित्थं जीवनस्यास्य इदं वै रङ्गरूपं किञ्चित् दुःखं किञ्चित् सौख्यं किञ्चित् दुःखं किञ्चित् सौख्यम् इदं वै छायातापं जीवनमित्थम्। मा विचिन्तयास्मिन् विजयः स्वस्ति वा पराजयः। मा विचिन्तयास्मिन् विजयः स्वस्ति वा पराजयः। त्वया सैव स्वीकर्तव्या जीवनरीतिर्या। त्यज निर्बन्धं मा बन्धे त्वं मुकुरं प्रतिमुहूर्तं जीवनमित्थम्। जीवनस्यास्य इदं वै रङ्गरूपं जीवनमित्थम्। रिचे गीतानुवाद स्पर्धा किल व्यापक स्तरे लोकेषु संस्कृतानुरागवर्धिनी सिद्ध्यति। तर्हि सूचनीयम् अभिनवं स्पर्धागीतम्। ज्योति मा प्रियाहि एवं विहाय किमेतत् जल्पनम् न ज्ञातं।
नैतत् जल्पनं सखी इदं तु नूतनं स्पर्धागीतम् अभी ना जाओ छोड़कर कि दिल अभी भरा नहीं अभी ना जाओ छोड़कर कि दिल अभी भरा नहीं। अस्य गीतस्य गेयतानुकूल मौलिकानुवादं प्रेषयितुम् अन्तिमः अवधिः अस्ति एप्रिल् मासीयः 10मो दिवसः। निर्णयघोषणं च तदनु 15 दिनाङ्के करिष्यते। गीतानुवादैः सह भवद्भिः सर्वैः वार्तावली विषयकाः स्वकीयानुभवाः अपि अवश्यमेव प्रेषणीयाः। वर्तमान सप्ताहे च अधिगतेषु भवदीयानुभवसूचकपत्रेषु अन्यतमे क्रमे विद्यालयी छात्रा सिमरन ठाकुरः लिखति यत् खेलक्रमे शिक्षणं रोचते मे, व्याकरणाय अतीव उपयुक्तं तत्। अस्मदीये फेसबुक सङ्केतपटले करुणा अग्रवालः सूचयति यत् एतन्निभ सुन्दर प्रस्तुत्यर्थं वार्तावली गणाय साधुवादाः। धन्यवादः महोदये। ट्विटर इति महासञ्जालमाध्यमेन संयुक्तोऽस्माकं दर्शकः जितेन्द्र पाण्डेयः लिखति यत् वार्तावल्यां प्रस्तुतसुभाषितमपि बहु सम्यक् अस्ति। धन्यवादः महोदय। ज्योतिः, अस्मदीय दर्शकाः पुनः स्मारणीयाः यत् अधुना वार्तावली कृते स्वीय प्रतिक्रियाः वीडियो मैसेज अर्थात् छायांकित दृश्य संदेश माध्यमेनापि प्रेषयितुं शक्यन्ति भवन्तः। मैं युवराज डीडी न्यूज़ पर वार्तावली का प्रोग्राम हर शनिवार और रविवार देखता हूं, जिससे मुझे संस्कृत सीखने में मदद मिलती है। तर्हि तत्कृतेऽपि प्रयतेरन् भवन्तः। वार्तावल्यां भवद्भिः सह संवादक्रमे सम्प्राप्ता अस्ति सम्प्रति अङ्कसमापनवेला। ग्रीष्मे प्रवर्धमाने सति समेषां सुस्थतायै कामनापूर्वकं प्रयामो वयम्। शुभमस्तु सर्वेभ्यः। न धनेन नो लोकेन न गृहेण द्वारे न धनेन नो लोकेन न गृहेण द्वारे श्वासस्य नाभिबद्धं प्रेम्णां प्रेमिणः वियुक्तो लोकः किन्तु न छिन्न किं रूपो बन्धोऽयं जीवनमित्थम् जीवनस्यास्य इदं वै रङ्गरूपं किञ्चित् दुःखम् किञ्चित् सौख्यम् इदं वै छायातापं निमित्तम्।